भविष्य पुराणम ब्राह्म पर्व चतुष्षष्टितमोध्याय उपवास महात्म्य वर्णने सप्तमी फल वर्णनम दिंडिर्वाच उपवासे सुरश्रेष्ठ कथम तुष्यति भास्कर परिहारांस्तथा चक्षु इत्याज्याश्चोपवासिभिः यद्यत् कार्यं यथा चैव भास्कराराधने नरै तत्सर्वं विस्तराद् ब्रह्मन् यथावत् वक्तुमर्हसि। ब्रह्मोवाच स्मृतसंपूजितो धूप पुष्पाण्यैर्भानुरादरात् भोगिनामुपकाराय किं पुनश्चोपवासिनाम्। उपावृत्तस्य पापेभ्यो यस्तु वासो गुणैः सह उपवासस विज्ञेयः सर्वभोगविवर्जितः। एकरात्रं द्विरात्रं वा त्रिरात्रं नक्तमेव च उपवासी रविं यस्तो भक्त्या ध्यायति मानवः। तन्नाम जापे तत्कर्म रतस्तद्गतमानसः निष्कामपुरुषो दिण्डे स ब्रह्म परमाप्नुयात्। यं च काममभिध्याय भास्करार्पितमानसः उपोषति तमाप्नोति प्रसन्ने खगमेखिलम्। दिण्डिरुवाच ब्राह्मणे क्षत्रियैर्वैश्यैः शूद्रैस्त्रीभिश्च कञ्जज संसारगर्ते पङ्कस्ते सुगति प्राप्यते कथम्। ब्रह्मोवाच अनाराध्य जगन्नाथं गोपतिं ध्वान्तनाशनम् निर्व्यलीकेन चित्तेन कप्रयास्यति सद्गतिम्। विषयग्राहि वै यस्य न चित्तं भास्करार्पितं सकतं पापपङ्काक्तो नरो यास्यति सद्गतिम्। यदि संसारदुःखार्तः सुगतिं गन्तुमिच्छसि तदाराधय सर्वेषं भास्करं ज्योतिषां पतिम्। पुष्पै सुगन्धैर्हद्यैश्च धूपै सागरो चन्दनैः वासोभिर्भूषणैर्भक्ष्यैर् उपवासपरायणः। यदि संसारनिर्वेदात् अभिवाच्यसि सद्गतिम् तदाराधय मार्तण्डं भक्तिप्रवणचेतसा। पुष्पाणि यदि तेन स्नुः शस्तपादपल्लवैः दूर्वाङ्करैरपि दिण्डे तदभावेर्च यार्यमम्। पुष्पपत्राम्बुभिर्धूपैर् यथा विभवमात्मनः पूजितस्तुष्टिमतुलां भक्त्या यात्येकचेतसा। यः सदायतने भानोः कुरुते मार्जनक्रियां स यात्युत्तमज्ञे स्थाने सर्वपापं व्यपोहति। यावत् पां सुकणिका मार्जन्ते भास्करालये दिनानि दिवि तावन्ति
तिष्ठत् यर्कः समो नरः अहन्यहनी यत् पापं कुरुते गणनायक गोचर्ममात्रं सम्मार्ज्य हन्ति तद्भास्करालये। यश्चानोलेपनं कुर्यात् भाणोरायतने नरः सोऽपि लोकं समासाद्य हंसेन सह मोदते। मृदा धातु विकारैर्वा वर्णकैर्गोमयेन वा उपलेपनकृद्यति मत्पुरं याणमास्थितः। उदकाभ्युक्षणं भाणोर्यक्करोति सदा गृहे सोऽपि गच्छति यत्रास्ते भगवान् यादसाम्पतिः। पुष्पप्रकरम् अत्यर्थं सुगन्धं भास्करालये अनुलिप्ते नरो दत्त्वा न दुर्गतिम् अवाप्नुयात्। विमानम् अतिशोभाढ्यं सर्वतो सुखभूषितं समाप्नोति नरो दत्त्वा दीपकं भास्करालये। यस्तु संवत्सरं पूर्णं तिलपात्रप्रदो नरः ध्वजं च भास्करे दद्यात् सममत्र फलं लभेत्। विधूतो हन्ति वा तेन दातुरज्ञानतकृतं पापं कर्तुर्गृहे भाणोर्दिवारात्रौ नराधिप। गीतवाद्यादिभिर्भानुं य उपास्ते तमोपहं गन्धर्वै नृत्यगीतैः स विमानस्तो निषेव्यते। जातिस्मरत्वं मेधां च ततो परमे स्मृतिं प्राप्नोति गणाशार्दूल कृत्वा पुस्तकवाचनम्। एवं खगेश्वरो भक्त्या येन भाणोरुपासितः स प्राप्नोति गतिं श्लाघ्यां यां यामिच्छति चेतसा। देवत्वं मनोजैकैश्चेत् गन्धर्वत्वं तथा परैः विद्याधरत्वम् अपरैः सम्राध्येह दिवकरम्। शक्रक्रतो शतेनेशम् आराध्य ज्योतिषाम्पतिं देवेन्द्रत्वं गतस्तस्मान् नान्यपूज्यतमक्वचेत्। ब्रह्मचारी गृहस्थानां वनस्थानां गणाधिप नान्यपूज्यस्ततास्त्रीणां रते देवं दिवाकरम्। मध्ये परिव्राजकानां सहस्रांशुं महात्मनां मोक्षद्वारं विशन्तीह तं रविं विजितात्मनां। एवं सर्वाश्रमाणां हि सहस्रांशुपरायणं सर्वेषां चैव वर्णानां ग्रहेशो वै गतिपरां। शृणुष्व गदत्तकाम्यान् उपवासांस्तथा परान् शृणु दिण्डे महापुण्यं फलकां सप्तमीं परां। आदित्याराधनायैनां सर्वपापहरां शिवां यामुपोष्य नरो भक्ति मुच्यते सर्वपातकैः। यथा लोकम् अवाप्नोति सूर्यस्यामिततेजसः अथ भाद्रपदे मासे
शुक्ल पक्षे समागते सोपोष्य प्रथमं तत् विधानं शृणु तत्र वै अयाचितं चतुर्थ्यां तु पञ्चम्यामेकभोजनम् उपवास परषष्ट्यां जितक्रोधो जितेन्द्रियः अर्चयित्वा दिनकरं गन्धधूपनिवेदनैः पुरत स्थंडिले रात्रौ स्वप्याद्देवस्य पुत्रक प्रद्यायन् मनसा देवं सर्वभूतार्ते नाशनं सर्वदोष प्रशमनं सर्वपातक नाशनं विबुद्धस्त्वथ सप्तम्यां कुर्याद् ब्राह्मण भोजनं पूजयित्वा दिनकरं पुष्पधूप विलेपनैः नैवेद्यं तात देवस्य फलानि कथयन्ति खर्जूर नालिकेराणि तथा आम्र फलानि तु मातुलिङ्ग फलान्येव कथितानि मनीषिभिः एतैश्च भोजयेत् विप्रान् आत्मना च प्रभक्षयेत् तथैषां चाप्यभावेन शृणुचान्यानि सुव्रत शालिगोधूमपिष्टानि कारयेत् गणनायक गुडगर्भकृतानीह घृतपाक्येन पावयेत् चातुर्यावकमिश्राणि आदित्याय निवेदयेत् अग्निकार्यम् अथो कृत्वा भ्रमणान् भोजयेत् ततः इत्थं द्वादश वैमासान् कार्यं व्रतम् अनुत्तमम् मासि मासि फलाहारः फलदायी फलार्चनः वर्षान्ते त्वथ कुर्वीत शक्त्या ब्राह्मण भोजनम् स्नानप्राशनयोश्चापि विधानं शृणु सुव्रत गोमूत्रं गोमयं क्षीरं दधि सर्पे कुशोदकं तिलसर्षपयोकल्कं श्वेतामृच्चापि सुव्रत दोर्वाकल्कं घृतं चापि गोशृङ्घक्षालितं जलं जातिगुल्मविनिर्यासः प्रशस्तस्नानकर्मणि प्राशने चाप्यथैतानि सर्वपापहराणि वै आदौ कृत्वा भाद्रपदं यथासङ्ख्यं विदुर्बुधाः इत्थं वर्षान् तमासाद्य भोजयित्वा द्विजोत्तमान् दिव्यान् भोगान् महादेव ततस्तेभ्यो निवेदयेत् फलानि तत् हैमानि यथाशक्त्या गणाधिप सवत्सामथ वा धेनुं भूमिं सस्यान्वितामथ प्रासादमथ वा भौमं सर्वधान्यसमन्वितं दद्याच्चुक्लानि वस्त्राणि ताम्रपात्रं सविद्रुमम् शक्तियुक्तस्य चैतानि दरिद्रस्य तु मे शृणु फलानि पिष्टकान्येषां तिलचूर्णान्वितानि तु भोजयित्वा द्विजान् दद्यात् राजतानि फलानि तु धातुरक्तं वस्त्रयुगम् अमाचार्याय निवेदयेत्
सहिरण्यं महादेव पंचरत्न समन्वितं इत्तं समाप्यते तत् पारणं वार्षिकान्तिकम् इत्येषा वै पुण्यतमा सप्तमी दुरितापः यामुपोष्य नरा सर्वे यान्ति सूर्यसलोकता पूज्यमान सदा देवैर्गन्धर्वाप्सरसां गणैः अनयमानवो नित्यं पूजयेद् भास्करं सदा दारिद्र्यदुःखदुरितैर्मुक्तो याति दिवाकरम् ब्राह्मणो मोक्षमायाति क्षत्रियश्चेन्द्रतां व्रजेत् वैश्यो धनधसालोक्यं शूद्रो विप्रत्वमाप्नुयात् अपुत्र लभते पुत्रं दुर्भगा सुभगा भवेत् यामुपोष्य च नारी मां सप्तमीं लोकपूजिताम् विधवा वा सति भक्त्या अनया पूजयेद्रविम् नान्यज्जन्मनि वैधव्यं नारी प्राप्नोति मानद चिन्तामणिः समाहेषा विज्ञेया फलसप्तमी पठतां शृण्वतां दिण्डे सर्वकामप्रदा स्मृता पठतां शृण्वतां दिण्डे सर्वकामप्रदा स्मृता इति श्रीभविष्ये महापुराणे शतार्धसाहस्र्यां संहितायां ब्राह्मे पर्वणि ब्रह्मदिण्डिसंवादे सप्तमी कल्पे फलसप्तमी वर्णनं नाम चतुष्षष्टितमोऽध्यायः।